ॐ श्री गणेशाय नमः। श्री प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीमि परिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः। सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, श्री शनैश्चर देवता, श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सह भूतवर्गा। प्राप्ते प्रदोषसमये हरपार्श्वसंस्था अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्यहृदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नाशां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव। करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरिर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्था दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः। सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरिरिदमनुत्तमं। कवचं देवतावासं। वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरिर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः। सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता। श्री शनैश्चर प्रीत्यर्थे। जपे विनियोगः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये। न दानाद्यैः सुकर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, श्री शनैश्चर देवता, श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानं। नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवाः प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्य हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, श्री शनैश्चर देवता, श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानं। नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरौ रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभाविनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, श्री शनैश्चर देवता, श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानं। नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्। ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ति प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जरकवचस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, श्री शनैश्चर देवता, श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नाशां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं शौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि परिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्तु नन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रविद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश कनकाच्चितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मजस्तालो निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः। सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपदगोरगसिद्धसाध्य विद्याधराममवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सह भूतवर्गा प्राप्ते प्रदोषसमये हरपार्श्वसंस्था। अतः प्रदोषे शिव एक एव पूज्योऽथ्यनान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः। प्रतिग्रहैर्वयो निन्ये न दानाद्यैषु कर्मभिः। अतिदारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ध्यानं नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरिरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वशितस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः।